सर्वेभ्यो नमो नमः। अत्र भवतां सर्वेषां इंटरमीडिएट चतुर्थ वर्गे स्वागतम्। नमो नमः महोदय। महोदय नमो नमः। नमो नमः महोदय। सन्ति सर्वे? उत्तमम् उत्तमम्। यथा अस्माकं प्रथम वर्गः, द्वितीय वर्गः, तृतीय वर्गः सुसंपन्नः, तत्र भिन्न भिन्न विषयाः आसन्। यथा पूर्वम् अस्माकं सम्भाषणवर्गः आसीत् 20 दिवसात्मकम्। अनन्तरम् इंटरमीडिएट फर्स्ट लेवल, तत्र विभक्तीनां पाठनं जातम्। अनन्तरम् इंटरमीडिएट द्वितीय वर्गः, तत्र प्रत्ययानां पाठनं जातम्। इंटरमीडिएट तृतीय वर्गः, तत्र विशेषण विशेष्य पाठनं जातम्। तत्र प्रायशः भवन्तः सर्वे अपि अहं चिन्तयामि त्रिषु वर्गेषु आसन्। केचन नूतनाः स्युः, तेषां मनसि एषः प्रश्नः स्यात् यत् अहं तु प्रथम वर्गे, द्वितीय वर्गे, तृतीय वर्गे न आसम्, तदा मम ज्ञानं कथं भविष्यति। एते सर्वे विषयाः स्वतंत्र विषयाः। भवन्तः प्रतिवर्गे भवति चेत् उत्तमम्, परञ्च यथा अधुना अस्माकम् अद्य आरभ्य ये वर्गः प्रारम्भः भवति, तस्मिन् वर्गे विषयः अस्ति लकाराणां पाठनम्। अस्माकम् अनुवाद यत्र वयं कुर्मः, अनुवाद कुर्मः,
तत्र लकाराणां विभक्तीनां द्वयोः बहु महत्वपूर्ण स्थानं भवति। तत्र लकाराणां पाठनम् एतस्मिन् वर्गे भविष्यति। अद्य अस्माकं प्रथमः दिवसः। पूर्वं देवमन्त्रेण प्रारम्भं कुर्मः, अनन्तरम् अस्माकं ये प्रशिक्षकः अस्ति तस्य परिचयं कारयामि, तथा महोदय साक्षात् कक्षा स्वीकरिष्यति। पूर्वं ध्येयमन्त्रः म्यूट् कृत्वा सर्वे म्यूट् कृत्वा ध्येयमन्त्रं वदेयुः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय निजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। यथा अहं पूर्वम् उक्तवान्, अत्र अस्माकं एषः चतुर्थवर्गः अस्ति, इंटरमीडिएट् पञ्चमः वर्गः। अनन्तरम् अस्माकम् एडवान्स् लेवल् फस्ट् सेकेण्ड् थर्ड् इति प्रारम्भः भविष्यति। अत्र अद्य अस्माकं मध्ये उपस्थितः अस्ति श्रीमान् जयदेव महोदय। भवत्सु बहवः जनाः महोदयं जानन्ति, कारणं महोदय प्रथमवर्गे, द्वितीयवर्गे, तृतीयवर्गे अपि अस्माकं सत्राणि स्वीकृतवान् अस्ति। ये नूतनाः सन्ति तेषां कृते अहं परिचयं वदामि। श्रीमान् जयदेव महोदय संस्कृतभारत्यां देहली प्रान्ते 8 विभागाः सन्ति। तेषु एकस्मिन् विभागे, केशवपुर विभागे विभाग संयोजक इति दायित्वं निर्वहति। महोदय देहल्यां सर्वकारीय संस्कृत अध्यापकः अस्ति, तथा महोदय पूर्वं सेनायामपि कार्यं कृतवान् अस्ति। महोदय संस्कृतभारत्याः बहु पुरातन कार्यकर्ता अस्ति, तथा महोदयस्य शिक्षणकौशलं बहु उत्तमम् अस्ति। हास्य माध्यमेन, अभिनव माध्यमेन, कथा माध्यमेन, गीत माध्यमेन सरलरीत्या कथं महोदयस्य पाठनं करणीयं, महोदयस्य अत्र विशिष्टता अस्ति। अद्य महोदय अस्माकं मध्ये भविष्यति। एतस्मिन् वर्गे प्रथम, द्वितीय, तृतीय दिवसे जयदेव महोदय अस्मान् पाठिष्यति। अहं जयदेव महोदयं निवेदयामि, कृपया आगत्य अद्यतन कक्षायाः प्रारम्भं करोतु। अस्माकं विषयं भविष्यति लकाराणां पाठनं। जयदेव महोदय। सर्वेभ्यो नमो नमः। सर्वे प्रसन्नाः, कुशलाः, स्वस्थाः, नमो नमः। कोरोना रहिताः। नमो नमः। नमो नमः। नमो नमः। आरम्भे वयम् एकं गीतं गायामः। कारणं समयः न्यूनः अस्ति, 1 होरा एव अस्ति, अतः किञ्चित् शीघ्रं कुर्मः। पठत संस्कृतं, पठत संस्कृतं, वदत संस्कृतं, वदत संस्कृतं, लसतु संस्कृतं चिरं, लसतु संस्कृतं चिरं, गृहे गृहे च पुनरपि, गृहे गृहे च पुनरपि, ज्ञानवैभवम्, वैभवम् वेदवाङ्मयम्, लसति यत्र भवभया, भवभया पहारि मुनिभिरार्जितं, कीर्तिरार्जिता, कीर्तिरार्जिता, यस्य प्रणयनात्, व्यास भाष्य कालिदास, कालिदास, बाण मुख्य कविभिः, मुख्य कविभिः पठत संस्कृतं, पठत संस्कृतं,
वदत संस्कृतम् वदत संस्कृतम् स्थानमूर्जितम् स्थानमूर्जितम् यस्य मन्वते यस्य मन्वते वाग्विचिन्तका हि वाक्षु वाग्विचिन्तिका हि वाक्षु यस्य वीक्ष्य मधुरताम् यस्य वीक्ष्य मधुरताम् यद्विना जना यद्विना जना नैव जानते नैव जानते भारतीय संस्कृतिं भारतीय संस्कृतं सनातनाभिधां वरां सनातनाभिधावराम् पठत संस्कृतं पठत पठत संस्कृतं संस्कृतं वदत संस्कृतं वदत संस्कृतं जयतु संस्कृतं जयतु संस्कृतं संस्कृतं संस्कृतिस्तथा संस्कृतिस्तथा संस्कृतस्य संस्कृतेश्च संस्कृतस्य संस्कृतेक्ष प्रणयनाच्च मनुकुलम् प्रणयनाच्यमनुकुलं जयतु संस्कृतं जयतु संस्कृतं जयतु मनुकुलम् जयतु मनुकुलम् जयतु जयतु संस्कृतं जयतु संस्कृतम् जयतु जयतु मनुकुलम् जयतु जयतु मनुकुलम् जयतु जयतु संस्कृतं जयतु जयतु संस्कृतं जयतु जयतु मनुकुलम् जयतु जयतु मनुकुलम् सर्वेभ्यो नमो नमः। सर्वेषाम् अस्माकं इंटरमीडिएट चतुर्थे स्तरे भवतां सर्वेषां हार्दिकं स्वागतं व्याहरामि। अद्य वयं लट लकार विषय पठिष्यामः। केवलं लट लकार विषय। लट लकार वर्तमान काल विषये भवति। वर्तमान काल यह समयः अधुना चलति। यह समयः अधुना चलति। सः समयः वर्तमान कालः भवति। बालकः पठति, बालकः लिखति, बालकः खादति, बालकः रोदिति, छात्रः पठति, यत् शिक्षकः पाठयति। अम्बा ददाति, पुत्रः स्वीकरोति। एवं वर्तमान काल वयं भविष्ये भूत विषये अपि चिन्तयामः, परन्तु अद्य अस्माकं सम्पूर्णं वर्तमान काल विषये भविष्यति। अहं शीघ्रं शीघ्रम् अभ्यासं भवतु एतस्य कृते स्लाइड शेयर करोमि। अस्तु तर्हि चलामः। दृश्यते? हाँ महोदय। पश्यन्तु। बालकः पुस्तकं पठति। बालकः पठति। बालकः किं पठति? बालकः पुस्तकं पठति। बालकः पुस्तकानि पठति। एकः एव बालकः अस्ति। सः पूर्वम् एकं पुस्तकं पठति, पश्चात् सः द्वितीयं स्वीकरोति, तृतीयं स्वीकरोति, बहूनि पुस्तकानि सः स्वीकरोति, पठति। अतः कर्ता एकः एव अस्ति, बालकः पुस्तकानि पठति, पुस्तकं पठति। अत्र बालकः कर्ता अस्ति, तस्य तदनुसारं क्रिया भवति। बालकः पठति, मध्ये यत् कर्म अस्ति तदनुसारं क्रिया न भवति। अतः
प्रथमे वाक्येपि बालकः, द्वितीय वाक्येपि बालकः, अग्रेपि पठति, परन्तु पुस्तकं पुस्तकानि, अत्र भेदः अस्ति। तर्हि बालकः पुस्तकं पठति, बालकः पुस्तकानि पठति। अग्रे अस्ति बालकाः पुस्तकं पठन्ति, बालकः पठति, बालकाः पठन्ति, बालकाः पुस्तकं पठन्ति, बालकाः पुस्तकानि पठन्ति। यथा भवन्तः जानन्ति एव, यदा कदा किं भवति, केचन छात्राः भवन्ति, एकं किमपि प्रियं पुस्तकं भवति, कोऽपि छात्रः आनयति स्वगृहात्, तदा एकमेव पुस्तकं बहवः बालकाः गोलाकाररूपेण, वृत्ताकाररूपेण उपविशन्ति, पठन्ति। पुस्तकम् एकमेव भवति, परन्तु सर्वे पठन्ति। तादृशी यदि स्थितिः भवति तर्हि बालकाः पुस्तकं पठन्ति। यदि प्रत्येक बालकः भिन्नं भिन्नं पुस्तकं पठति, यदि प्रत्येक बच्चा अलग अलग पठति, तदा बालकाः पुस्तकानि पठन्ति। अत्र यत् जो ध्यान देने वाली बात है तदस्ति बालकः पठति, बालकाः पठन्ति। यदि एकवचनस्य कर्ता अस्ति तर्हि बालकः क्रिया अपि पठति, यदि बहुवचनस्य कर्ता अस्ति बालकाः तर्हि क्रिया अपि बहुवचनस्य पठन्ति। बालकः पठति, बालकाः पठन्ति। अत्र कर्म विषये अपि किञ्चित् पश्यन्तु। बालकः पुस्तकं पठति, बालकः पुस्तकानि पठन्ति, बालकः पुस्तकानि पठति। द्वितीयं वाक्यं बालकाः पुस्तकं पठन्ति, बालकाः पुस्तकानि पठन्ति। तृतीयं वाक्यम् अस्ति सः पुस्तकं पठति, सः सर्वे जानन्ति, वः सः पुस्तकं पठति, सः पुस्तकानि पठन्ति, सः पुस्तकानि पठन्ति। ते पुस्तकं पठन्ति, ते सर्वे जानन्ति, बहवः छात्राः सन्ति, पुरुषाः सन्ति, युवकाः सन्ति, ये केऽपि सन्ति, दूरे सन्ति, वे ते पुस्तकं पठन्ति, ते पुस्तकानि पठन्ति, ते पुस्तकानि पठन्ति। अत्र पर्यन्तं स्पष्टमस्ति? अस्ति स्पष्टमस्ति। अग्रे पश्यन्तु। बालकः किं पठति? बालकः पुस्तकं पठति, बालकः पुस्तकं पठति, बालकः पुस्तकं पठति। बालकः कुत्र पठति? बालकः विद्यालये पठति, बालकः विद्यालये पठति। स्पष्टमस्ति? स्पष्टमस्ति। उपरि आसीत् किं पठति? पुस्तकं पठति। अधः स्थान विषय अस्ति, कहाँ पर पढ़ता है, कुत्र पठति? बालकः विद्यालये पठति। अत्र पश्यन्तु। सैनिकः सुन्दरः अस्ति, सैनिकः कीदृशः अस्ति? सुन्दरः अस्ति। सैनिकः एकः अस्ति। कति सैनिकाः? सैनिकः एकः अस्ति। सैनिकः वीरः अस्ति। भवन्तः विशेषण विषये पठितवन्तः, विशेषण के विषये भवन्तः पठितवन्तः खलु? सैनिकः वीरः अस्ति। सैनिकः अस्ति, सैनिक है, सोल्जर है। तर्हि सैनिकः अस्ति, सैनिकः अस्ति, सैनिकः वीरः अस्ति, सैनिकः एकः अस्ति, सैनिकः सुन्दरः अस्ति। अधुना बहुवचनं पठामः। सैनिकाः नगरे सन्ति। कुत्र सन्ति? सैनिकाः नगरे सन्ति। सैनिकाः सम्यक् सन्ति, सैनिकाः सम्यक् सन्ति। सैनिकाः वीराः सन्ति, सैनिकाः सन्ति। अत्र पश्यन्तु। अस्ति सन्ति, अस्ति सन्ति। यदि एकवचनम् अस्ति अस्ति, यदि बहुवचनम् अस्ति सन्ति। क्रियापदम्। एषः एव लट् लकारः अस्ति, अस धातोः लट् लकारः अस्ति। अस्ति सन्ति प्रथमे पुरुषे। अत्र
पठ धातोः लट लकारे प्रथमे पुरुषे एकवचने पठति। पठ धातोः लट लकारे प्रथमे पुरुषे बहुवचने पठन्ति। बहुवचने पठन्ति, एकवचने पठति। स्पष्टमस्ति? पठति, पठन्ति, अस्ति, सन्ति। स्पष्टमस्ति? अग्रे अस्ति स्वस्य विषये, उत्तम पुरुष विषये, स्वस्य विषये। अहं लेखकः अस्मि। अहम अस्मि, अहम अस्मि, अहम लेखकः अस्मि। अहम ग्रामे अस्मि, अहम अस्मि, अहम लेखकः अस्मि। आई एम इज ए राइटर, मैं लेखक हूँ। अहम ग्रामे अस्मि, अहम कुत्र अस्मि? अहम ग्रामे अस्मि। मैं कहाँ हूँ? अहम ग्रामे अस्मि। अहम अस्मि, मैं हूँ। वयम एकम जी महोदय, एकम प्रश्न। अहम ग्रामे अस्मि, यहाँ पे ग्रामे सप्तमी विभक्ति हमने लिया है अधिकरण में, ग्राम में। तथापि यहाँ पे अहम ग्रामे इसलिए यूज हुआ है, ग्राम में। जी, प्रष्टुम किम इच्छति भवती? यहाँ पे हमने अहम ग्रामे अस्मि में ग्रामे में ये वाला विभक्ति क्यों यूज किया है, ग्रामे? जी जी, कारणमस्ति। भवती कुत्र वसति? अहम दिल्ली नगरे अस्मि। तो भवत्याः यत् उत्तरम् अस्ति तत्रैव भवत्याः उत्तरमपि अस्ति। भवती उक्तवती अहम देहली नगरे अस्मि। भवती स्वयं उक्तवती खलु अहम देहली नगरे अस्मि। क्योंकि ये यूज हुआ है यहाँ पे, इसलिए मैंने वो यूज किया। जी जी, कारणम् अस्ति। अहम कर्ता अस्ति, अस्मि क्रिया अस्ति, परंतु यत् ग्रामे अस्ति तत् आधार अस्ति। मैं कहाँ पर हूँ ये बताने के लिए मैं गांव में हूँ। ओके, मैं गांव में हूँ। प्रथमे स्तरे भवन्तः विभक्ति विषये पठितवन्तः, विभक्ति के विषय में पढ़ा था। तो उसमें सप्तमी विभक्ति में पढ़ाया था ना, आधारोधिकरणम। तो ये ग्राम आधार है, अधिकरण है ये। ओके। आप गांव में हैं, आप पेड़ पे बैठे हुए हैं, आप गाड़ी में हैं, आप विमान में हैं, आप कहाँ पर हैं? आप जमीन पे हैं, आप आसमान में हैं, आप कहाँ पर हैं? तो वो एक अगर हम कहेंगे कक्षा, कक्षा में है, कक्षायाम। कक्ष में है, कक्ष में है, कक्षे। अच्छा, वो पुल्लिंग स्त्रीलिंग पुल्लिंग की वजह से फर्क है। कौन से वाला? पुत्र? ये कक्षा। कक्षा आकारान्तं भवति, कक्षा आकारान्तं भवति, अतः कक्षायाम। याम, ओके। कक्षायाम। ग्रामः पुल्लिंग शब्दः अस्ति, अतः ग्रामे। तो भवत्याः नाम? पूनम। पूनम जी, अस्तु। अग्रे चलामि। जी, आम एवं वदतु। आम आम। अग्रे चलामि। अस्तु। वयं लेखकाः स्मः। वयं लेखकाः स्मः। वयं गायकाः स्मः। वयं गृहे स्मः। वयं गृहेषु स्मः। अस्मि एकवचनस्य कृते, स्मः बहुवचनस्य कृते। अहम अस्मि, अहम ग्रामे अस्मि, अहम अस्मि, अहम लेखकः अस्मि, अहम गायकः अस्मि, अहम नायकः अस्मि, अहम छात्रः अस्मि, अहम शिक्षकः अस्मि, अहम देशभक्तः अस्मि, अहम नर्तकः अस्मि, अहम रक्षकः अस्मि, अहम सैनिकः अस्मि, अहम भक्षकः अस्मि। न, अहम निपुणः अस्मि, अहम दक्षः अस्मि, अहम उत्तमः अस्मि, अहम श्रेष्ठः अस्मि। स्पष्टमस्ति? वयं लेखकाः स्मः, वयं गायकाः स्मः, वयं नायकाः स्मः, वयं देशभक्ताः स्मः, वयं सैनिकाः स्मः, वयं छात्राः स्मः, वयं शिक्षकाः स्मः, वयं भारतीयाः स्मः। स्पष्टमस्ति? वयं गृहे स्मः, वयं स्मः कभी यूज करते हैं? यत्र वयं भवति, यत्र बहुवचनं भवति, तत्र बहुवचनस्य कृते वयं कर्ता भवति, स्मः क्रिया भवति।
गुरुजी अस्मः न भवति। अस्मः नहीं, पश्यतु अस्मि अस्ति, एक वचने अस्मि अस्ति, बहुवचने स्मः भवति। एक वचने अस्मि, बहुवचने स्मः। भवन्तः पूर्वं न दृष्टवन्तः वा? पहले भवन्तः न दृष्टवन्तः, पूर्वमपि तो पाठितवन्तः वयम्। अस्मि स्मः एतस्य विषये वयं पूर्वमपि पाठितवन्तः। अहम् अस्मि वयं स्मः, अहम् अस्मि वयं स्मः, एतस्य विषये वयं पूर्वम् अपि पाठितवन्तः। अस्ति, सन्ति, अस्मि, स्मः, स्पष्टमस्ति? प्रथमे पुरुषे एकवचने अस्ति, बहुवचने सन्ति, उत्तमे पुरुषे एकवचने अस्मि, बहुवचने स्मः। स्पष्टमस्ति? स्पष्टं। स्मरणं जातम्? स्मरणं जातम्। आम्। अस्तु, तर्हि अग्रे चलामि। आम् गुरुजी। अस्तु, अग्रे चलामि। तो अत्र पश्यन्तु, वयं लेखकाः स्मः, वयं गायकाः स्मः, वयं गृहे स्मः, वयं गृहेषु स्मः। यदि वयं एकस्मिन् गृहे भवामः तर्हि वयं गृहे स्मः, वयं स्वस्वगृहे भवामः तर्हि वयं गृहेषु स्मः। हम सभी अलग अलग घरों में बैठ के कक्षा ले रहे हैं ना, अतः वयं गृहेषु स्मः। और यदि वयं एकस्मिन् गृहे यदि त्रयः जनाः, चत्वारः जनाः, पञ्च जनाः यदि भवामः तर्हि वयं गृहे स्मः। स्पष्टमस्ति? अस्मि, स्मः, स्पष्टमस्ति? अहं, वयं, स्पष्टमस्ति? आम् आम्। अस्तु, अग्रे चलामि। अग्रे पश्यन्तु, बालकः अस्ति, बालकः अस्ति, कः क्षम्यतां, बालकः पठति, बालकाः पठन्ति, अहं पठामि, वयं पठामः। बालकः पठति एक वचने, बहुवचने बालकाः पठन्ति, छात्रः पठति, छात्राः पठन्ति, युवकः पठति, युवकाः पठन्ति, गायकः पठति, गायकाः पठन्ति, नायकः पठति, नायकाः पठन्ति, पुत्रः पठति, पुत्राः पठन्ति। स्पष्टमस्ति? अहं पठामि, वयं पठामः। स्पष्टमस्ति? अग्रे अग्रे अहं न वदिष्यामि, कारणम् अतः वारं वारं पृच्छामि। 3-4 स्लाइड पश्चात भवन्तः एव वदिष्यन्ति। अत्र अहं पूर्णरूपेण स्पष्टता भवेत्, अतः एवं वारं वारम् अधिकं वदामि। अग्रे अस्ति, सः लिखति, ते लिखन्ति, अहं लिखामि, वयं लिखामः। सः लिखति, ते लिखन्ति, अहं लिखामि, वयं लिखामः। भवान् लिखति, आप, यू, भवान् लिखति, भवन्तः लिखन्ति, आप लिखते हैं, आप लिखते हैं। अहम लिखामि, वयं लिखामः। सः लिखति, ते लिखन्ति, अहम लिखामि, वयं लिखामः। भवान् लिखति, भवन्तः लिखन्ति, भवन्तः लिखन्ति, भवन्तः लिखन्ति। अत्र पश्यन्तु, सः अत्र अभवत्। अग्रे अस्ति, सः गृहे अस्ति, ते गृहे सन्ति। सः कुत्र अस्ति? सः गृहे अस्ति। ते कुत्र सन्ति? ते गृहे सन्ति। अहं गृहे अस्मि, वयं गृहे स्मः, वयं गृहे स्मः। अहम् अस्मि, वयं स्मः, सः अस्ति, ते सन्ति। सा अस्ति, यदि स्त्रीलिंगे भवति तर्हि सा अस्ति, ताः सन्ति। अहम् अस्मि, वयं स्मः, अहम् अस्मि, वयं स्मः। भवती अस्ति, भवत्यः सन्ति। अहम् अस्मि, वयं स्मः। अत्र त्रिषु वाक्येषु अहम् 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 अस्ति, परन्तु या प्रथमा पंक्ति अस्ति तत्र सः पुल्लिंगे, द्वितीया पंक्ति अस्ति तत्र सा स्त्रीलिंगे, तृतीया पंक्ति अस्ति भवती, आप, स्त्रीलिंग कृते आप स्त्रीलिंगे। तो अत्र स्पष्टता अस्ति। अग्रे चलामि वा? हरि ओम्। आम्। अग्रे चलामि महोदय। अस्तु, अग्रे पश्यतु। अधुना यथा वयं पठितवन्तः, शिवः
दृश्यते शिवः आम् आम् महोदय ग्रन्थः ददाति, शिवः ग्रन्थः ददाति। अधुना भवन्तः वदन्तु, शिवः ग्रन्थं ददाति, शिवः ग्रन्थं वदति, शिवः ग्रन्थं पठति, शिवः ग्रन्थं पठति, शिवः ग्रन्थं लिखति, शिवः ग्रन्थं शृणोति। पार्वती गीतं शृणोति, पार्वती गीतं वदति, पार्वती गीतं लिखति, पार्वती गीतं पठति। स्पष्टमस्ति वा? मित्रं श्लोकं वदति, मित्रं श्लोकं पठति, मित्रं श्लोकं लिखति, मित्रं श्लोकं शृणोति। यथा यह कह अपि क्रियां करोति, जो कोई जैसे भी क्रिया करता है, पढ़ने की, लिखने की, सुनने की, बोलने की, खाने की, पीने की, तथा वयम् अत्र प्रयोगं कर्तुं शक्नुमः। स्पष्टता अस्ति वा? तर्हि अहं नाम वक्तुं न शक्नोमि, कारणं मोबाइल द्वारा पाठयामि। अतः भवन्तः कृपया एकवारं एक कृत्वा अभ्यासं वदन्ति वा? अत्र वाक्यानि वदन्ति वा? आम् महोदय। जी वदतु, नाम वदतु, वाक्यानि वदतु, शीघ्रं शीघ्रं। शीघ्रं वदन्तु कृपया। शिवः पठति। उच्चैः वदतु कृपया किञ्चित्। उत्तमं। शिवः ग्रन्थं पठति। उत्तमं। पार्वती श्लोकं वदति। वदति। उत्तमम्। अहम् एकं मित्रं गीतं पठति। अहम् एकं गीतं गायामि। महोदय, अत्र अहं पर्यन्तं न गतमस्ति। अधुना केवलं प्रथमे पुरुषे अस्ति, एकवचने अस्ति। यत् स्लाइड भवन्तः पश्यन्ति खलु, स्लाइड आप देख रहे हैं, तं दृष्ट्वा कृपया वदन्तु। कारणं यत् भवन्तः वदन्ति तत् सम्बन्धितम् अपि अग्रे आगमिष्यति। गुरुजी अहं वदामि, रमेश देवानी। शीघ्रं शीघ्रं वदतु कृपया। शिवः ग्रन्थं वदति, पठति, पार्वती गीतं शृणोति, मित्रं श्लोकं पठति, सः कथां शृणोति, सा रामायणं पठति, एषः भगवद्गीताम् अस्ति। कुत्र अस्ति? एषः भगवद्गीतां पठति, वदति, लिखति, शृणोति, ददाति। यथा वयम् उपहारं ददामः खलु। अहं वदामि। जी वदतु। एषः भगवद्गीता अस्ति। शिवः ग्रन्थं पठति, पार्वती गीतं गायति, मित्रं श्लोकं वदति, सः कथां शृणोति, एषः भगवद्गीतां लिखति, एषा चित्रं करोति, एतत् व्याकरणं लिखति, तत् अभिज्ञान शकुन्तलं शृणोति, भवान् अभ्यास पुस्तिकां ददाति। जी उत्तमम् उत्तमम्। अधुना अहम् एकैकस्य नाम वदामि, सः एव वदतु, कारणम् अहं द्वितीय डिवैस् ऑन कृतवान्। निकुञ्ज जी, भवान् उक्तवान् वा? न महोदय, शिवः ग्रन्थं पठति। जी जी शीघ्रं शीघ्रं। पार्वती गीतं शृणोति, मित्रं श्लोकं वदति, सः कथा पठति, सा रामायणं पठति, एषः भगवद्गीता लिखति, एषा चित्रं करोति, एषा स्लाइड चेंज। जी जी जी। भवान् अभ्यास पुस्तिका लिखति, भवती लेखनी ददाति, कः
ग्रंथम पठति कः पठति का पठति किम किम करोति किम ददाति किम मित्रं स्नानं करोति मित्रः मित्र शब्द नपुंसकलिङ्गं भवति अस्तु स्पष्टमस्ति अग्रे चलामि अग्रिमां पश्यामः पश्यन्तु शिवः ग्रन्थालये अस्ति पार्वती पार्वती कलाशालायाम् अस्ति पार्वती कुत्र अस्ति पार्वती कलाशालायाम् अस्ति मित्रं काश्याम् अस्ति सः ग्रामे अस्ति सा बालिका अस्ति सा बालिका अस्ति एषः सम्यक् अस्ति एषा लेखिका अस्ति एतत् मन्दिरम् अस्ति तत् अभिज्ञान शाकुन्तलम् अस्ति भवान् गृहे अस्ति भवान् गृहे अस्ति भवती नगर्याम् अस्ति कति पाकशालाः सन्ति कति एका पाकशाला अस्ति अन्तिमं त्यजतु अस्तु मनीषा गर्ग जी वदति वा शीघ्रं शीघ्रं वाई विजयलक्ष्मी महोदय जी नमस्ते वदति वा नमस्ते हाँ शिवः ग्रंथालये अस्ति जी पार्वती कलाशालायाम् अस्ति उत्तमं मित्रं काश्याम् अस्ति उत्तमं सः ग्रामे अस्ति उत्तमं सा बालिका अस्ति उत्तमं एषः सम्यक् अस्ति एषा लेखिका अस्ति एतत् मन्दिरम् अस्ति तत् अभिज्ञानशाकुन्तलम् अस्ति भवान् गृहे अस्ति भवती नगर्याम् अस्ति उत्तमं कति पाकशालाः सन्ति उत्तमम् उत्तमम् अग्रे रमेश दुबे जी नमस्ते एकवारं भवान् अपि शीघ्रं शीघ्रं वदति वा शिवः ग्रन्थालये अस्ति पार्वती कलाशालायाम् अस्ति मित्रं काश्याम् अस्ति सः ग्रामे अस्ति सा बालिका अस्ति एषा सम्यक् अस्ति एषा लेखिका अस्ति एतत् मन्दिरम् अस्ति तत् अभिज्ञान शाकुन्तलम् अस्ति भवान् गृहे अस्ति भवती नगर्याम् अस्ति कति पाकशालाः सन्ति सन्ति उत्तमम् अग्रे चलामः महोदय अभिज्ञान शाकुन्तलं किम् अस्ति अभिज्ञान शाकुन्तलम् एकं पुस्तकम् अस्ति धन्यवाद महोदय अभिज्ञान शाकुन्तलं कालिदास महाकवि कालिदास महोदयस्य प्रसिद्धम् एकं पुस्तकम् अस्ति धन्यवाद महोदय पता नहीं है जी जी अग्रे चलामः पश्यन्तु बालकाः ग्रन्थं वदन्ति बालिकाः गीतं पठन्ति अथवा गायन्ति मित्राणि भवन्तः पूर्वम् अभ्यासं कृतवन्तः खलु एतेषां सर्वेषां विषये अहं पूर्वं स्लाइड् यत् शेर् कृतवान् स्पष्टता कृते अधुना भवन्तः वदन्तु इत्युक्ते अधुना भवताम् अहं दर्शितवान् अब प्रैक्टिकल आपको करना है तो वंदना हिंगडागले जी नमस्ते वदति वा शीघ्रं शीघ्रं वंदना जी बालकाः ग्रन्थं वदन्ति उत्तमं शीघ्रं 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 बालकाः ग्रन्थं वदन्ति बालिकाः गीतं पठन्ति मित्राणि श्लोकं पठन्ति ते कथाः वदन्ति एते रामायणं लिखन्ति ताः भगवद्गीतां वदन्ति एताः चित्रं करोति तानि कुर्वन्ति तानि व्याकरणं लिखन्ति एतानि अभिज्ञानशाकुन्तलं पठन्ति
भवन्तः अभ्यासपुस्तिका लिखन्ति भवत्यः लेखनी ददन्ति भवत्यः लेखन्या लेखनी भवत्यः लेखनीं लेखनीं पुनः वदतु। अंतिमं वाक्यं पुनः वदतु कृपया। भवत्यः लेखन्यां लिखन्ति लेखन्यां या तो भविष्यति लेखन्या, यदि लिखन्ति एवं करोति चेत भवत्यः बहुवचनम् अस्ति खलु, भवति भवत्यौ भवत्यः बहुवचनम् अस्ति, तो भवत्यः एकं पुस्तकं पठितुं शक्नुवन्ति। आप कई एक पुस्तक से पढ़ तो सकते हैं, लेकिन कई मिलके क्या एक पेन पकड़ के लिख सकते हैं? तो थोड़ा अव्यावहारिक हो जाएगा। तो सभी अलग अलग लेखनी से लिखेंगे ना। लेखन्या लेखनीभ्यां लेखनीभिः, नद्या नदीभ्यां नदीभिः, तो लेखनीभिः भवत्यः लेखनीभिः। स्पष्टमस्ति? अस्तु, धन्यवादः बहु धन्यवादः। अग्रे यह विभक्ति साधन रूपेण प्रयोगं भवति। जी महोदय, जी महोदय, धन्यवाद। अग्रे अस्ति होरानन्तरं महोदय वर्कशीट दद्मः आम् न प्रैक्टिस कर्तुं। किं महोदय? अधुना स्क्रीन्शॉट् स्वीकुर्वन्तु खलु ग्रुप् मध्ये। अहं वदामि, अधुना भवन्तः स्क्रीन्शॉट् स्वीकुर्वन्तु। ग्रुप् मध्ये ददातु न भवान्। देखो, तद् मम पार्श्वे नास्ति, तत् संगठनं निर्णयं करोति, मम पार्श्वे निर्णय क्षमता नास्ति। तो यथा संगठनम् इच्छति तथा संगठनं करोतु। होरानन्तरं तो सर्वे विस्मृतवान्। नहीं, प्रैक्टिसं किमर्थं खलु? स्क्रीन्शॉट् अभ्यासं करोमि अभ्यासपुस्तिका मध्ये। स्क्रीन्शॉट् स्वीकुर्वन्तु, अत्र का समस्या अस्ति? बहुकालपर्यन्तम् एका एव स्क्रीन् भवति, तर्हि भवन्तः अत्र स्क्रीन्शॉट् स्वीकुर्वन्ति। पूनम चौधरी जी नमस्ते। नमस्कार। महोदय, एक प्रश्न पूछना था जो इससे रिलेटेड नहीं है। मैं स्क्रीनशॉट लेती हूँ पर कहाँ पे जाता है वो पता ही नहीं चल रहा कंप्यूटर पे। पश्चात वार्तालापम करोतु, पश्चात वार्तालापम, बाद में बात करेंगे, आपको बताएंगे ये। अस्तु, भवान् वर्कशीट ददातु। जी महोदय, कक्षा पश्चात चर्चां कुर्मः। अधुना पठतु कृपया, कक्षा के बाद इस पे चर्चा कर लेंगे। अब कृपया पठतु एक बार जी। अग्रे चलामः। पूनम चौधरी जी नमस्ते। नमस्कार। नमस्कार। अभी हम वदति वा शीघ्रं शीघ्रं। बालकाः ग्रन्थः वदन्ति। पुनः वदतु। बालकाः ग्रन्थः वदन्ति। ग्रन्थः ग्रन्थः न महोदय, ग्रन्थं, सॉरी, बालकाः ग्रन्थं पठन्ति। वदन्ति अपि भवितुं शक्नोति, परन्तु ग्रन्थं भविष्यति। ओके ओके ओके। अशोकः गीतं वदन्ति। सः श्लोकः। पुनः वदतु, किं वाक्यम् उक्तवती? गीतं गीतं। पूर्णवाक्यं पुनः वदतु। ओके, पहला वाला ग्रंथ। ओके, नहीं, आपने अभी जो बोला है उसको पूरा। ओके, अशोकः गीतं वदन्ति। अशोकः गीतं वदन्ति। अशोकः कहाँ से लिए? पहली बात तो ये है, और दूसरी बात यदि ले भी आए तो चिंता नास्ति। अशोकः अस्ति चेत वदति। वदति। अशोकः गीतं वदति। अशोकः गीतं वदति। और जब यदा भवती अशोकम आनीतवती, जब आप अशोक को ले ही आए हैं, उससे जब गीत गवाए रहे तो वदति न करके गायति करो। तो अशोकः गीतम गायति। मम निवेदनम अस्ति। अच्छा, जरूरी नहीं है कि हमको ये यूज कर रहे हैं, ये जो आप येलो में है स्क्रीन पे, जरूरी नहीं है ना कि ये यूज करना। नहीं, अहम तदेव निवेदनम करोमि यत् भवन्तः पश्यन्ति
कृपया तदेव यदि वदन्ति चेत अन्य ये शृण्वन्ति तेषां कृते भ्रमः न भवति। अब स्क्रीन पे कुछ है, आप कुछ बोल रहे हैं, तरी अन्य ये न्यूतनाः सन्ति अथवा किंचित भ्रमः भवति। भी क्या हो रहा है, स्क्रीन पे तो कुछ दिखाया जा रहा है, बोला कुछ जा रहा है। तो यदि ये स्क्रीन उपरि अस्ति तदेव वदन्तु कृपया, एतद् मम विशेष निवेदनम् अस्ति। जी वदतु शीघ्रं शीघ्रं कृपया। सः श्लोकः वदति। महोदय सः श्लोकं वदति। श्लोकं वदति, ओके। सः कथा, अत्र सः अपि नास्ति। एकवारं पश्यतु, अत्र बहुवचनम् अस्ति, पश्यतु। अत्र बालकाः बालिकाः मित्राणि ते एते ताः एताः तानि एतानि भवन्तः भवत्यः, और कर्तापि बहुवचनस्य क्रियापि बहुवचनस्य। अतः कृपया एकवारं स्क्रीन पश्यतु और तदनुसारं बालकाः श्लोकं वदन्ति। उत्तमम्। ओके। सः कथा पठति। सः कथां पठति। सः कथां पठति। सः रामायणं पठति। महोदय फिर आप सह रामायणं तत्तु सम्यक् अस्ति। अहं वदामि महोदय अत्र बहुवचनम् अस्ति। ओके। एक बार भवती शृणोतु, एक बार आप सुने। डॉक्टर देवकी नंदन शर्मा जी नमस्ते। डॉक्टर देवकी नंदन शर्मा जी नमस्ते। नमस्ते महोदय। कथं सन्ति भवन्तः, सम्यक् सन्ति वा? हाँ सम्यक् अस्मि। एकवारं शीघ्रं शीघ्रं वदति वा, एते शृण्वन्ति चेत् बहु लाभः भविष्यति। बालकाः ग्रन्थं पठन्ति, बालिकाः गीतं वदन्ति अथवा शृण्वन्ति भी संभव। मित्राणि श्लोकं पठन्ति, ते कथां शृण्वन्ति, एते रामायणं पठन्ति शृण्वन्ति अपि, ताः भगवद्गीतां शृण्वन्ति, एताः चित्रं रचयन्ति, तानि व्याकरणं पठन्ति, एतानि अभिज्ञान शाकुन्तलं पठन्ति, भवन्तः अभ्यास पुस्तिकां लिखन्ति, भवत्यः लेखनीं भवत्यः लेखनीं के स्थाने लेखनी भवितुं शक्नोति वा? लेखन्या लिखन्ति। भवत्यः लेखनीभिः लिखन्ति। भवत्यः इदमपि समीचीनं। जी धन्यवाद देवकी जी। भवतः बहु बहु धन्यवादः। पूनम चौधरी जी अधुना किंचित स्पष्टमस्ति वा? ओके। अब अहम अभ्यासं करोमि। जी जी अधुना स्पष्टता अस्ति। ओके जी अग्रे चलामि वा? जी जी अधुना दिव्या शर्मा जी नमस्ते। देवकी जी धन्यवाद। दिव्या शर्मा जी। आश्रमे सन्ति, नटाः कलाशालायां सन्ति, गुरुकुलानि काश्यां सन्ति, सः ग्रामे सन्ति। न सः ग्रामे अस्ति। आगच्छति। सत्यं सः ग्रामे अस्ति। उत्तमम्। सा बालिका अस्ति, एषः सम्यक् अस्ति। एक मिनट दिव्या जी तिष्ठतु। पूनम चौधरी जी पश्यतु, अत्र वयं केवलं सन्ति लिखितवन्तः, परन्तु दिव्या जी यथा कर्ता अस्ति तथैव प्रयोगं करोति। यदि एकवचनस्य कर्ता अस्ति चेत् एकवचनस्य प्रयोगं करोति, बहुवचनस्य कर्ता अस्ति चेत् बहुवचनस्य प्रयोगं करोति। तो मत हो जाना कि यहाँ तो लिखा तो संति था और ये दिव्या जी अस्ति कैसे बोल रही है।
अनुसारं वदति। हाँ दिव्या जी अग्रे वदतु कृपया। एषा लेखिका अस्ति, एतत् मन्दिरम् अस्ति, तत् अभिज्ञानशाकुन्तलम् अस्ति, भवान् गृहे अस्ति, भवती नगर्याम् अस्ति। एतेषां सर्वेषां बहुवचनमपि वक्तुं शक्नोति वा? वदतु कृपया। ते ग्रामे सन्ति। ते ग्रामे सन्ति। उत्तमं। ताः बालिकाः सन्ति। उत्तमं। एते सम्यक् सन्ति। उत्तमं। एताः लेखिकाः सन्ति। उत्तमं। एतानि मन्दिराणि सन्ति। उत्तमं। तानि अभिशाकुन्तलानि सन्ति। महोदय अभिज्ञान शाकुन्तलं तो एकमेव अस्ति। पुस्तकत्रयम् अस्ति अथवा पुस्तकचतुष्टयम् अस्ति अथवा 5 पुस्तकानि सन्ति, पूरे सन्ति, दूर रखी हुई 5 किताबें, तो तदा भवती किं वदिष्यति? जी वदतु अग्रे। भवत्या भवान् बहुवचने किं महोदय? भवन्तः। भवन्तः गृहे सन्ति। उत्तमं। गृहे सन्ति अपि और गृहेषु सन्ति अपि, द्वयं शुद्धं भवति। भवत्याः नगर्यां सन्ति। उत्तमम् उत्तमं, बहु बहु धन्यवादः। भवती कुत्र वसति दिव्या जी? अहं झुंझुनू जनपदे निवसामि। कस्मिन् ग्रामे? पिलोद ग्रामे। अस्तु, किं करोति? शिक्षिका अस्ति वा? न, शास्त्री तृतीयवर्षस्य छात्रा अस्मि। उत्तमम् उत्तमं, बहु उत्तमं। नून्यागोल्डा ग्रामतः अस्मि अहम्। उत्तमं, धन्यवाद भवत्याः। रमेश जी KAW। रमेश जी नमस्ते। नमस्ते नमस्ते महोदय। रमेश जी। हाँ महोदय। अहम् उत्तम पुरुष विषय अस्ति। अहं ग्रंथं पठामि, अहं गीतं पठामि, अहं गीतं वदामि, अहं गीतं लिखामि, अहं गीतं गायामि, किमपि प्रयोगं भवितुं शक्नोति। अहं श्लोकं पठामि, वदामि, लिखामि, गायामि, अहं कथां पठामि, अहं रामायणं पठामि, अहं भगवद्गीताम्, अहं चित्रं किं पश्यामि, अहं व्याकरणं पठामि, अहम् अभिज्ञानशाकुन्तलं स्वीकरोमि अथवा पश्यामि अथवा वदामि, अहम् अभ्यासपुस्तिकां पठामि, वदामि, लिखामि, यदा कदा जब मस्ती के मूड में हो तदा अहम अभ्यास पुस्तिकां गायामि और अहम लेखनीं स्वीकरोमि। तो भवान एवं वदति वा? आहो महोदय। अहं ग्रन्थं ग्रन्थं वदामि, अहं श्लोक लिखामि, अहं अहं श्लोकं वदामि, अहं कथां वदामि, अहं रामायणं वदामि, अहं भगवद्गीता। उत्तमं रमेश जी, उत्तमं, धन्यवाद। पांचाली जी वदति वा? आं महोदय। शीघ्रं वदतु कृपया। पठामि, अहं उच्चैः वदतु, किञ्चित् उच्चैः वदतु। अहं ग्रन्थं पठामि, अहं गीतं गायामि, अहं श्लोकं पठामि, अहं कथयामि, अहं रामायणं वदामि, अहं भगवद्गीतां लिखामि। उत्तमम् उत्तमम् उत्तमं, धन्यवादः, उत्तमं, बहुत अच्छा। राजेश्वरी जी नमस्ते। अग्रे वदति वा? अग्रे वदतु कृपया। अग्रे जी। अहं चित्रं पश्यामि, अहं व्याकरणं पठामि, अहम् अभिज्ञानशाकुन्तलं लिखामि, अहम् अभ्यासपुस्तिकां स्वीकरोमि। उत्तमम् उत्तमं, धन्यवाद। निवेदनम् अस्ति, यदा भवन्तः वदन्ति
तदा कृपया वीडियो ऑन कुर्वन्तु। कारणम् एतत् रिकॉर्डिंग गच्छति तो भवतामपि चित्रं गच्छति तत्र तद् सम्यक् भवति। और यदि वीडियो ऑन कुर्वन्ति चेत् साक्षात् दर्शनं भवति चेत् जो डायरेक्ट क्लास में अनुभव होता है ना तथा अनुभूति भवति। तो अतः सर्वे एव वीडियो ऑन कुर्वन्तु कृपया। रेणुका जी नमस्ते। रेणुका जी नमस्ते। वदति वा शीघ्रं शीघ्रम् एकवारम्? अहं भगवद्गीतां पठामि, अहं चित्रं लिखामि, अहं व्याकरणं पठामि, अहम अभ्यासपुस्तिका लिखामि, अहम श्लोकं वदामि, अहम गीतं गायामि। उत्तमम्। अभ्यास पुस्तिका वाला पुनः वदति वा एकवारम्? अहम अभ्यासपुस्तिकं लिखामि, पुस्तिकं वदामि, पठामि। अभ्यास पुस्तिका पठामि। उत्तमं, धन्यवादः। विजयलक्ष्मी जी कृपया म्यूट करोतु। देवी जानी जी नमस्ते। देवी जानी जी नमस्ते। देवी जानी जी नमस्ते। न वदति। जी परशुना जी नमस्ते। नमो नमः महोदय। जी वदति वा? वयं ग्रंथं पठामः, वयं गीतं वदामः, वयं श्लोकं लिखामः, वयं रामायणं पठामः, वदति वा बहुवचनं? वदति। वयं ग्रन्थं पठामः, वयं गीतं वदामः। उच्चैः वदतु, किञ्चित् उच्चैः वदतु। वयं ग्रन्थं पठामः, वयं गीतं पठामः, वयं श्लोकं पठामः, वदामः, लिखामः, गायामः, स्वीकुर्मः, पश्यामः। विसर्ग अस्ति, अन्ते विसर्ग अस्ति, अतः तत् वदतु। वयं ग्रन्थं पठामः, वयं गीतं वदामः, वयं श्लोकं वदामः, वयं कथां लिखामः, वयं रामायणं गायामः। उत्तमं, धन्यवाद, बहुत अच्छा, उत्तमं। मेहता जी नमस्ते। नितिन कुमार मेहता जी नमस्ते। वदति वा? वयं ग्रन्थं पठामः, वयं गीतं वदामः, वयं श्लोकं पठामः, वयं कथां लिखामः, वयं रामायणं। अत्र पश्यतु, सम्यक् अस्ति, तत्र नास्ति कोऽपि दोषः। वाक्ये भवान् वदति दोषः नास्ति, परन्तु यदि वो एक सार्थक वाक्य भी बन जाए ना तो इतोपि आनंदं भवति। यथा वयं गीतं, भवान् उक्तवान् गीतं तु वदामः, कथा आगतवती तदा समस्या आगतवती, कथां गायामः तो उल्टा सुल्टा भवति। गीतं गायामः, कथां वदामः, तो दोनों का व्यावहारिक हो जाएगा। अस्माकं पार्श्वे 1 2 3 4 5 षड् विकल्पाः सन्ति, तासु यत् उत्तमं भवति तस्य चयनं करोतु। और यदि वाक्य पूर्ति भवति चेत समस्या नहीं, वाक्य तो बन जाएगा वो, लेकिन वो सार्थक भी हो तो और अच्छा लगता है। जी वदतु। वयं ग्रन्थं पठामः, वयं गीतं गायामः, वयं श्लोकं वदामः, वयं कथां लिखामः। उत्तमम् उत्तमम् उत्तमम्, बहुत अच्छा, उत्तमम्। सुवर्णा गुंगे जी नमस्ते। नमस्ते। कथमस्ति भवती? सम्यक् अस्ति वा? कुशलिनी अस्मि। भवती कुत्र अस्ति? अहं पुणे नगरे वसामि। भवती पुणे नगरे अस्ति? आम् आम्। एतद् वाक्यं भवती वदतु, भवती कुत्र अस्ति? अहं पुणे नगरे वसामि। अस्मि अस्मि वसामि। कारणं नगरे अस्मि। अस्तु, अधुना भवती
स्क्रीन् पश्यतु, तत्र अस्मि स्मः, क्षम्यतां, वयम् आश्रमे स्मः, वयं कलाशालायां स्मः, वदति वा? आमाम्, वयं आश्रमे स्मः, वयं कलाशालायां स्मः, वयं काश्यां स्मः, वयं ग्रामे स्मः, वयं बालिका स्मः, वयं सम्यक् बालिकाः स्मः, वयं सम्यक् स्मः, वयं लेखिका स्मः, वयं मन्दिरे स्मः, वयं अभिज्ञानशाकुन्तलं वयं अत्र किम् आगच्छति? त्यजतु, चिन्ता नास्ति। वयं गृहे स्मः, वयं नगर्यां स्मः, वयं पाकशालायां स्मः। यद् अभिज्ञान शाकुन्तलम् अस्ति, एतद् संभवम् अस्ति, शायद किसी पिक्चर हॉल का अथवा ऑडिटोरियम का नाम अभिज्ञान शाकुन्तलम हो, एतद् संभवं भवति। कारणम् अस्माकं ये यथा उपरि अस्ति कलाशाला, यत् कला भवनं भवति, तस्य नाम अभिज्ञान शाकुन्तलम भवितुं शक्नोति। यदि तादृशी स्थितिः अस्ति चेत् वयम् अभिज्ञान शाकुन्तले स्मः। अस्तु, बहु उत्तमम्। अग्रे अस्ति अपना स्क्रीन। विमला जी नमस्ते। नमो नमः। नमस्ते। वदति वा शीघ्रं शीघ्रम् एकवारं? वयम् आश्रमे स्मः, वयं कलाशालायां स्मः, वयं काश्यां स्मः, वयं ग्रामे स्मः, वयं बालिकाः स्मः, वयं सम्यक् स्मः, वयं लेखिकाः स्मः, वयं मन्दिरं गच्छन्ति, वयं मन्दिरे स्मः, वयं अभिज्ञान शाकुन्तले स्मः। जी जी, धन्यवादः, उत्तमं। वयम् आवरण सहिताः स्मः। अहं बहुवारं निवेदनं कृतवान् यत् यदि भवन्तः वदन्ति चेत् वीडियो ऑन कृत्वा वदन्तु, परन्तु वयम् आवरण सहिताः स्मः। उत्तमं, धन्यवादः। वीडियो नहीं है मेरे इसमें। उत्तमम् उत्तमं, बहु कैमरा नहीं है। बहु सम्यक् प्रकारेण भवती उक्तवती। लता जी नमस्ते। नमस्ते महोदय। कथम् अस्ति भवती? सम्यक्, कुशलिनी। एकवारं शीघ्रं शीघ्रं वदति वा? वयम् आश्रमे स्मः, वयं कलाशालायां स्मः, कलाशालायां स्मः, वयं काश्यां स्मः, वयं ग्रामे स्मः, वयं बालिकाः स्मः, वयं सम्यक् स्मः, वयं लेखिकाः स्मः, वयं मन्दिरे स्मः, वयं गृहे स्मः, वयं नगर्यां स्मः, वयं पाकशालायां स्मः। अधुना सर्वे स्वस्य स्तरं पश्यन्तु। देखो, हम अपने आप आश्रम है, कलाशालायां, अरे बाप रे कहाँ गया, ग्राम है, ग्रामे, बालिकाः, सम्यक् लेखिका, स्वयमेव वयं चिन्तनं कृत्वा शुद्धं वाक्यं वदामः। तर्हि अधुना अस्माकं स्थितिः बहु सम्यक् अस्ति, बहु उन्नता अस्ति। मम कृते बहु हर्षस्य विषयः अस्ति एषः। उत्तमम्। अग्रे अस्ति, अग्रे कः अस्ति? कविता जी, रमेश जी, अस्मिता चौहान जी। अस्मिता चौहान जी नमस्ते। आम महोदय। अस्मिता जी, अत्र भवती पश्यतु एकवारं स्क्रीन। सः, आम महोदय। तत्, एषः, एषा, एतत्। आम। एकवचनम् अस्ति। आम। ते, ताः, तानि, एते, एताः, एतानि। बहुवचनम्। उपरि पठति, ददाति, गच्छति, इच्छति, लिखति, पश्यति एकवचने, खादन्ति, नृत्यन्ति, शृण्वन्ति, स्थापयन्ति बहुवचने। तो एकवारं भवती वाक्यानि वदति वा? आम महोदय। जी, वदतु कृपया। सः, वीडियो
कृपया। जी शीघ्रं शीघ्रं वदतु। महोदय वीडियो ऑन नहीं हो रहा है। चिंता नास्ति वदतु। सः धनं ददाति, ते धनं ददति, सा काशीं गच्छति, ताः काशीं गच्छन्ति, तत् ग्रामम् इच्छति, तानि ग्रामम् इच्छन्ति, एषः सम्यक् पश्यति, एते सम्यक् पश्यन्ति, एषा लेखिका लिखति, एता लेखिका लिखन्ति, एतत् मन्दिरं स्थापयति, एतानि मन्दिरं स्थापयन्ति। उत्तमं, धन्यवादः। उत्तमं। जितेंद्र शास्त्री जी नमस्ते। नमस्कार महोदय। महोदय वदति वा एकवारं? सः आश्रमः पठति, ते आश्रमे पठन्ति। सः आश्रमं पठति। न महोदय, आश्रमे। आश्रमे पठति। हाँ, सः आश्रमे पठति, ते आश्रमे पठन्ति। सा धनं ददाति, ता धनं दास्यन्ति। वदिष्यामि महोदय। ददति। तत् काशीं गच्छति, तानि काशीं गच्छन्ति, एषा बालिका लिखति, एतानि बालकानि न, तानि बालिकानि एता बालिका लिखन्ति, एतत् लेखिका लिखति, एतानि। पुनः वदतु। न, क्षम्यतां महोदय। एतत् मन्दिरं गच्छति, एतानि मन्दिरं गच्छति। निर्जीव अस्ति महोदय एतत्तु। जी नहीं, मित्रस्य कृते वयं प्रयोगं कर्तुं शक्नुमः। भवतः मित्रमस्ति कोऽपि? भवतः उदाहरणं यथा एतत् मम मित्रमस्ति। एतत् मम मित्रमस्ति, एतानि मम मित्राणि सन्ति। हाँ तो जी तो तत्र भवान् एतत् प्रयोगं कर्तुं शक्नोति मित्रस्य कृते। एतत् गृहं मम मित्रस्य अस्ति। एतानि प्रकाराणि महोदय। मम मित्रस्य अस्ति। अस्तु, सम्यक्। परन्तु अत्र यत् क्रियापदानि सन्ति तेषां प्रयोगं कृत्वा वदतु। एतत्। अस्तु मास्तु, धन्यवादः। प्राजक्ता चांदेकर जी। आं महोदय। नमस्ते जी। नमस्ते, नमो नमः। अहं चिन्तयामि भवती बहु प्रतीक्षायाम् आसीत्। अहं नाम वदामि, भवती साक्षात् अनम्यूट् करोति तुरन्त सत्वरम्। अस्तु, वदतु कृपया। जी वदतु कृपया। सः आश्रमे पठति, सा धनं ददाति, एषः काश्यां गच्छति, एषः काशीं गच्छति, सः ग्रामम् इच्छति, लिखति, सः सम्यक् पश्यति। रमेश जी KWA कृपया म्यूट करोतु। रमेश जी KWA कृपया म्यूट करोतु। ताः लेखिका लिखन्ति, एताः मन्दिरे नृत्यन्ति, ताः अभिज्ञानशाकुन्तलं शृण्वन्ति, ते गृहं स्थापयन्ति। जी धन्यवादः। आनयन्ति। धन्यवादः महोदय। म्यूट करोतु कृपया। कमल कुमार शर्मा जी नमस्ते। कमल कुमार शर्मा जी।
कविता जी। आम महोदय, नमो नमः। अहम आश्रमे पठामि, अहम धनम ददामि, अहम काशीं गच्छामि, अहम ग्रामम इच्छामि, अहम बालिका लिखामि, अहम बालिकायै लिखामि, अहम बालिकायै लिखामि। देवकीनंदन जी सम्यक् अस्ति। अहम बालिकायै लिखामि। डॉक्टर देवकीनंदन जी, अहम सम्यक् पश्यामि, अहम लेखिकाः खादामि, असम्यक् भविष्यति। अस्तु, महोदय, अहम बालिकायै लिखामि। अहम बालिकायै लिखामि। सम्यक् अस्ति। हाँ, सम्यक् अस्ति। बालिका के लिए कुछ लिखता हूँ। हाँ हाँ, सम्यक् सम्यक् महोदय। जी जी, अस्तु। कविता जी, वाक्यानि वदति वा एवं? आम महोदय। जी, वदतु कृपया। अहम आश्रमे निवसामि, अहम धनम ददामि, अहम काशीं गच्छामि, अहम ग्रामे निवसामि, अहम भवती निवसामि एतस्य प्रयोगं द्विवारं कृतवती। अतः अत्र अग्रे पश्यन्तु। पठामि, ददामि, गच्छामि, इच्छामि, लिखामि, पश्यामि, खादामि, नृत्यामि, शृणुमः, स्थापयामः, एतेषामपि प्रयोगं करोतु। निवेदनमस्ति। आं महोदय। अहम काशीम् इच्छामि, अहम ग्रामे गच्छामि, अहम सम्यक् गच्छामि, अहम ग्रामं गच्छामि, अहम काशीं गच्छामि, अहम काशीं गच्छामि, अहम ग्रामं इच्छामि, गच्छामि। अहम बहुवचनं वदतु अधुना। बहुवचनं वदतु अधुना। अहम बहुवचनं वदतु। वयं मन्दिरं गच्छन्ति। न महोदय, वयं मन्दिरं महोदय गच्छामः। आं महोदय। उत्तमपुरुष अस्ति खलु? आं महोदय। उत्तमपुरुष अस्ति। और यदि अत्र वयं मन्दिरं नृत्यामः, वयं मन्दिरं नृत्यामः, अत्र प्रयोगं कृत्वा वदतु। वयं मन्दिरं गच्छामः। न, अहं वदामि, भवत्याः पार्श्वे कर्ता अस्ति वयं, क्रिया अस्ति नृत्यामः, मध्ये अस्ति मन्दिरम्। अधुना वाक्यं वदतु। वयं मन्दिरं नृत्यामः। अस्तु, एवं न भवति। वयं मन्दिरे मन्दिरे यदा भगवद्गीता भवति, यदा भागवतं भवति, यदा किमपि मन्दिरे कार्यक्रमः भवति, तदा जनाः तत्र नृत्यन्ति खलु? तो कुत्र नृत्यन्ति? मन्दिरे नृत्यन्ति। वयं मन्दिरे नृत्यामः। उत्तमम्। वयं मन्दिरे महोदय स्थापयामः। चलति खलु? नहीं, चलिष्यति, परन्तु अधुना यदि नृत्यामः लिखा हुआ अस्ति चेत् भवती नृत्यामः वदतु। वस्तूनि सन्ति, फलानि सन्ति, भवती मन्दिरं गच्छति, फलानि स्वीकृत्य गच्छति, तो वयं मन्दिरे फलानि स्थापयामः। सम्यक् अस्ति, परन्तु अत्र वाक्यमस्ति वयं मन्दिरं नृत्यामः। एतद् विभक्तिप्रयोगं कृत्वा वदतु। वयं मन्दिरे नृत्यामः। जी, अग्रे। वयं अभिज्ञान शकुन्तलं श्रयामः। जी जी, उत्तमं, बहुत अच्छा, उत्तमं उत्तमं। कुत्र वसति भवती? अहं दिल्ली नगरे निवसामि।
किं कार्यं करोति? अहं कुत्र शिष्या अवगतम्? अस्ति। कुत्र? अस्मिन् विद्यालये? महाविद्यालये देशबन्धु। शिक्षिका अस्ति भवती? न महोदय, छात्रा? अहं छात्रा अस्मि। उत्तमं, धन्यवादः। अग्रे अस्ति मौमिता सूत्रधारजी। मौमिता सूत्रधारजी, मौमिता सूत्रधारजी न वदति। व्यास जी, पार्थ सारथी, पार्थ सारथी व्यास जी नमस्ते। व्यास जी, पार्थ सारथी व्यास जी न वदति। परमिला सैल जी नमस्ते। परमिला जी न वदति। आम कः वदति, कृपया नाम वदति वा? पार्थ सारथी व्यास। पार्थ सारथी जी नमस्ते। जी नमस्ते। पश्यतु, सः अस्ति, ते सन्ति। सः अस्ति, ते सन्ति। सः कुत्र अस्ति, कृपया वदति वा? सः आश्रमे अस्ति, ते आश्रमे सन्ति। सा धनं ददति, सा धनं ददन्ति। पुनः वदतु, एकवारम् उच्चैः वदतु कृपया। सा धनं ददति, सा धनं ददति। सा ग्रामं गच्छति। नहीं, सा धनं ददति पूर्वं भवान् एवम् उक्तवान्। सा धनं ददति। ददति, सा धनं ददाति। सा धनं ददाति। अत्र न अस्ति और सन्ति एतेषां प्रयोगं करोतु कृपया। तद् धनम् अस्ति। चिन्तयतु, भवान् यत्र उपविष्टः अस्ति, आप जहां बैठे हुए हैं, किंचित दूरे धनम अस्ति, किंचित दूरे, और भवान् द्रष्टुं तदा भवान् किं वदिष्यति? तत् धनम् अस्ति। जी जी, अधुना तानि धनं सन्ति। तानि धनानि सन्ति। तानि धनानि सन्ति। जी। एषः बालकः अस्ति। एषः, पुनः वदतु। एषः बालकः अस्ति। बालकः अस्ति। उत्तमम्, एषः बालकः अस्ति। एते बालकाः सन्ति। उत्तमम्। एषा बालिका अस्ति। एषा बालिका अस्ति। उत्तमम्। एताः बालिकाः सन्ति। उत्तमम् उत्तमम्। तत् चित्रमस्ति। एतानि चित्राणि सन्ति। उत्तमम् उत्तमम्। रविंद्र आईफोन, रविंद्र आईफोन जी नमस्ते। टूट जाएगा। सुधा डी, सुधा डी जी नमस्ते। बेटा फूट जाएगा। सुधा डी जी नमस्ते। नमो नमः महोदय। नमस्ते जी। एकवारं वदति वा? अहम आश्रमे अस्मि, वयं मंदिरे स्मः, वयं गायिकाः स्मः। वदति वा? आं महोदय। वदतु कृपया। अहं काशीम् अस्मि। अहं काश्याम् अस्मि। अहं काश्याम् अस्मि। अहं ग्रामेण अस्मि। न, अहं गांव में, ग्रामे अस्मि। जी। वयं मंदिरे स्मः। उत्तमम्। वयं गृहं गच्छामः। वयं नगरे स्मः। वयं नगरे स्मः। उत्तमम्। वयं गृहे स्मः। उत्तमम्। वयं सम्यक् स्मः। उत्तमम्।
उत्तमम उत्तमम उत्तमम। संजोय कुमार जी नमस्ते। अस्तु महोदय, हरि ओम। हरि ओम महोदय, एकवारं वदति वा? अहम् आश्रमे अस्मि। वयम् आश्रमे स्मः। अहं ग्रामे अस्मि। वयं गायिकाः स्मः। वयं गायिकाः स्मः। स्मः। आम् महोदय। जी जी। अहं नायकः अस्मि। उत्तमं, भवान् नायकः अस्ति, उत्तमं। वयं सम्यक् स्मः। वयं सम्यक् स्मः। कारणं क्षेत्रीयतायाः दोषः अस्ति। भारतस्य एकस्मिन् क्षेत्रे अस्मः अयोजयित्वा वदन्ति, तत्र भवतः दोषः नास्ति, तस्मिन् सम्पूर्णे क्षेत्रे अस्मः एवं वदन्ति। परन्तु यदि पठति चेत् पश्यतु, स्मः अर्धसकार अस्ति। अधुना सम्यक् द्रष्टुं शक्नोति? आम् आम् महोदय। जी जी स्मः। जी स्मः स्मः, उत्तमम्। अग्रे। अहं लेखिका अस्मि। अहं लेखकः अस्मि। लेखकः अस्मि। यदि महिला वदति चेत् अहं लेखिका। वाक्ये अशुद्धः, वाक्यम् अशुद्धं नास्ति, परन्तु भवान् पुरुषः अस्ति, अतः अहं वदामि अहं लेखकः अस्मि एवं वदतु। अस्तु महोदय। वयं गायकाः स्मः। उत्तमं, धन्यवादः, उत्तमम्। अन्य कोऽपि वक्तुम् इच्छति वा? अधुना पर्यन्तम् अवसरः न दत्तः। यदि कोऽपि वक्तुम् इच्छति, पश्चात् वदति मेरे को तो मौका दिया ही नहीं, मेरे से तो पूछा ही नहीं, एवं यदि कोऽपि वदति चेत् अधुना वक्तुं शक्नोति। वक्तुम् इच्छामि महोदयः। जी जी वदतु कृपया, मम सौभाग्यम्। अहम् आश्रमे अस्मि। अहं काश्याम् अस्मि। वयं मन्दिरे स्मः। अहं लेखिका अस्मि। वयं गायिका स्मः। अहं सम्यक् अस्मि। वयं पाकशालायां स्मः। वयं नगर्यां स्मः। अस्तु, भवन्तः पाकशालायां सन्ति, अतः अहं बुभुक्षितो अस्मि, अहमपि भोजनं करोमि। अस्तु, सम्यक्। तर्हि किमस्ति, अन्य कोऽपि वक्तुम् इच्छति? महोदय अधुना पाकशालायां गतवती, भोजन निर्माणं करिष्यति, अतः अन्य वदन्तु कोऽपि वक्तुम् इच्छति चेत्। धन्यवादः, भवती बहु सम्यक् प्रकारेण उक्तवती। धन्यवादः महोदय। कुत्र वसति भवती? अहं सूरत् नगरे, गुजरात प्रदेशे। किं कार्यं करोति? अहं गृहिणी अस्मि। उत्तमं, बहु सम्यक् प्रकारेण भवती उक्तवती। अन्य कोऽपि वक्तुम् इच्छति? कृपया शीघ्रं वदतु। अहं वक्तुम् इच्छामि। जी जी वदतु। अहं काश्याम् अस्मि। वयं सम्यक्। विना दृष्ट्वा वदतु। जी हाँ वदतु। अहं नगरे अस्मि। वयं गृहे स्मः। अहं सम्यक् अस्मि। वयं मन्दिरे स्मः। उत्तमम् उत्तमम्। अहम् अस्मि, वयं स्मः, अहं पठामि,
वयं पठामः, अहं लिखामि, वयं लिखामः, अहं गायामि, वयं सर्वे मिलित्वा गायामः, अहं बुभुक्षितः अस्मि अतः अहं खादामि, वयं सर्वे खादामः। सम्यक्। अहं पश्यामि, अहं पश्यामि नीलम महोरात्रा महोदयां, रमेश महोदयं, गुंगे महोदयां, मेहता महोदयं अहं पश्यामि। वयं सर्वे यत् अस्माकं स्लाइड अस्ति, यत् अस्माकं स्लाइड अस्ति, वयं सर्वे तत् चित्रं पश्यामः, वयं पश्यामः। अहं वदामि, वयं वदामः, अहं शृणोमि, वयं शृणुमः। स्पष्टमस्ति? अहं ददामि, वयं दद्मः। स्पष्टमस्ति? सः पठति, ते पठन्ति, सः लिखति, ते लिखन्ति, सः खादति, ते खादन्ति, सः चलति, ते चलन्ति, सः धावति, ते धावन्ति, सः गायति, ते गायन्ति। स्पष्टमस्ति? यदि महिला अस्ति, सा लिखति, ताः लिखन्ति, सा वदति, ताः वदन्ति, सः नृत्यति, ताः नृत्यन्ति। स्पष्टमस्ति? बालिका आगच्छति, बालिकाः आगच्छन्ति, महिला गच्छति, महिलाः गच्छन्ति, शिक्षिका लिखति, शिक्षिकाः लिखन्ति। स्पष्टमस्ति? यदि स्पष्टमस्ति तर्हि शीघ्रम् एकं गीतं गायामि, कथां श्रावयामि, हास्यकणिकां श्रावयामि। अस्तु, एकां हास्यकणिकां श्रावयामि। एकवारं किं भवति, कविसम्मेलनं भवति। किं भवति? कविसम्मेलनं। तर्हि यदा कदा किं भवति, वयं यत् इच्छामः तत् न भवति। अर्थात् अस्माकं या इच्छा अस्ति तदनुगुणं कोऽपि कविः न आगच्छति चेत् मनसि बहु दुःखं भवति। और यदि वयं बलिष्ठाः भवामः, ताकत्वर भवामः, तदा किं चिन्तयामः, इदरा तेरा अधुना तेरा उपचारं करोमि। यदि वयं दुर्बलाः भवामः चेत् किं भवामः, अयि भो किं करोमि, यथा अस्ति तथैव अधुना तो शृणोमि, किमपि कर्तुं न शक्नोमि। तादृशी एव एकवारं स्थितिः भवति, तादृशी एव स्थितिः भवति। कविसम्मेलनं भवति, कविः आशानुगुणं न आगच्छति, तदा कोऽपि बलिष्ठः भवति, सः किं करोति, कविः किं वदति, हास्यकथा अस्ति। कीदृशी कथा अस्ति? हास्यकथा अस्ति। एकदा एकस्मिन् नगरे कविसम्मेलनं भवति। कविसम्मेलनं भवति। किं भवति? 2-3 जनाः, जनद्वयं जनत्रयम् अन्म्यूट् कृत्वा उत्तरं वदन्तु। एकदा एकस्मिन् नगरे कविसम्मेलनं भवति। किं भवति? कविसम्मेलनं कुत्र भवति? नगरे। एकस्मिन् नगरे। कदा भवति? एकदा भवति। प्रतिदिनं एकः एव कविः तत्र निमन्त्रितः भवति। प्रतिदिनं एकः एव कविः तत्र निमन्त्रितः भवति स्म। निमन्त्रितः कविः किं करोति? आगच्छति। निमन्त्रितः कविः आगच्छति। तत्र ये समुपस्थिताः जनाः भवन्ति, उपस्थिताः सहृदय जनाः भवन्ति, स्वरचितां कवितां श्रावयति। किं करोति? स्वरचितं कवितां श्रावयति। स्वरचितां कवितां श्रावयति। सम्मेलनस्य तृतीय दिवसे निमन्त्रितः यः कविः अस्ति तस्य नाम अस्ति भण्डारीलाल महोदयः। तस्य नाम किम् अस्ति? भण्डारीलाल महोदयः स्वरचितायाः कवितायाः यदा
आवृत्तिः आरम्भं करोति पादद्वयस्य वाचनं करोति तत्पश्चात् सः पश्यति, सः किं पश्यति यत् धृतयष्टिः लठधारी धृतयष्टिः कश्चित् विशालकायः युवकः मंचस्य अधः एक पार्श्वाद अपरम, एक पार्श्वाद एक हाथ दूर, एक पार्श्वाद अपरम पार्श्वं चलति एवं अत्र किं करोति? अत्र सः धृतयष्टि अस्ति, लठधारी अस्ति, दंडधारी अस्ति, एवं चलति मंचस्य अग्रे एवं चलति। मध्ये मध्ये नेत्रे विस्फार्य, नेत्रे विस्फार्य पश्यति। यदा एवं पश्यति तदा कवि महोदयस्य किं भवति? भयं भवति। एषः दंडधारी युवकः, विशालकायः युवकः एवं पश्यति, मां पश्यति, मंचस्य उपरि पश्यति। ततः भीतः भंडारीलाल महोदयः पदम एकं कष्टेन अग्रे पठित्वा वदति, केवलम एकं पदम अग्रे पठति, वदति भोः यदि मम कविता भवते न रोचते, मम कविता भवते न रोचते, तर्हि अहम अत्रैव समापयामि। कुत्र समापयामि? अत्रैव समापयामि। परन्तु भवान एवं भ्रमन् विस्फारिते नेत्रे च दर्शयित्वा मां न भावयतु। एतत् श्रुत्वा सः विशालकायः जनः वदति भवान् निर्भयं भयरहितं कवितां श्रावयतु। भवान् भयरहितं भूत्वा निर्भयं कवितां श्रावयतु। मम कापि आपत्तिः नास्ति, अहं भवतः कापि हानिं न करिष्यामि, अहं भवतः कापि हानिं न करिष्यामि। भवान् अस्माकं अतिथिः, भवतः कः दोषः? आपका नास्ति अत्र कोऽपि दोषः। अहं तु तम अन्वेषयामि यः भवन्तम् अत्र आहूतवान्। अहं तम अन्वेषयामि यः भवन्तम् अत्र आहूतवान्। स्पष्टं? कथा समाप्ता। कथा कथम आसीत्? अस्तु, तर्हि एकां हास्यकणिकामपि श्रावयामि।
कश्चित् अपरिचितः युवकः, कश्चित् अपरिचितः युवकः कमपि भद्रजनं प्रति वदति, भद्रजनं कथयति, महाशये मह्यं शतरूप्यकाणि, मह्यं शतरूप्यकाणि दातुं शक्नोति, मह्यं शतरूप्यकाणि दातुं शक्नोति। भद्रजनः किं वदति, परम् अहं भवन्तं न जानामि, अहं भवन्तं न जानामि। अपरिचितः युवकः वदति, महोदय एतद् अर्थम् एव, एतद् अर्थमेव भवन्तं याचे, ये मां जानन्ति, ये मां जानन्ति ते तु कदापि न दास्यन्ति, तेषु कदापि न दास्यन्ति, न दास्यन्ति, ये मां जानन्ति ते मां कदापि न दास्यन्ति, भवान् मां न जानाति अतः अहं याचे। स्पष्टं? तर्हि अधुना समयः अस्ति 8:30 अधिकं जातं। यदि सम्यक् अवगच्छन्ति चेत् गीतं गायामः, अन्यथा श्वः मिलामः, श्वः मिलामः। कोऽपि किमपि प्रष्टुम् इच्छति तर्हि गायतु, गीतं गायतु, किमपि प्रष्टुम् इच्छति चेत् प्रष्टुं शक्नोति। अस्तु, अस्माकं गीतम् अस्ति, कः, यथा अहम् अस्मि, अहं कृशः अस्मि, कोऽपि स्थूलः भवति, कोऽपि उन्नतः भवति, कोऽपि वामनः भवति, कोऽपि मूढः भवति, कोऽपि चतुरः भवति, कोऽपि रोगी भवति, कोऽपि वृद्धः भवति, कोऽपि अलसः भवति, सर्वेषां भिन्न भिन्न स्वभावः भवति। कः किं न कर्तुं शक्नोति, कः किं न कर्तुं शक्नोति, तस्य उपरि एकं गीतम् अस्ति। अभिनय द्वारा किञ्चित् प्रयासं करोमि, अहं गायामि, भवन्तः अनुगायन्तु। गीतस्य शीर्षकम् अस्ति नैव शक्तः, नैव शक्तः। कः किं कर्तुं न शक्नोति, कौन क्या नहीं कर सकता, तस्य उपरि गीतम् अस्ति। अंधः किमपि न द्रष्टुं शक्तः, किमपि न द्रष्टुं शक्नः, अंधः किमपि न द्रष्टुं शक्तः, अंधुम किमपि न द्रष्टुं शक्नः, शक्तः। पंगुः, यह लंगड़ा भवति, पंगुः क्वापि न चलितुं शक्तः, पंगुं क्वापि न चलितुं शक्तः, पंगुः क्वापि न चलितुं शक्तः, पंगुं क्वापि न चलितुं शक्तः। मूकः किमपि न वक्तुं शक्तः, मूकपि किमपि न वक्तुं शक्तः। मूकः, मूकः गूंगा, मूकः किमपि न वक्तुं शक्तः, मूकः किमपि न वक्तुं शक्नः। बधिरः श्रोतुं भवति अशक्तः, बधिरः श्रोतुं भवति अशक्तः, मूढ़ः, मूढ़ः मूर्खः, मूढ़ः बोद्धुं न भवति शक्तः, न भवतु न शक्तः। न चापि भीरुः योद्धुं शक्तः, न चापि भीरुः योद्धुं शक्तः। शयने रोगी भवति अशक्तः, प्रतिस्पन्दनं न आगच्छति, क्रियायाः यदा प्रतिक्रिया न भवति तर्हि
क्रिया अपि न भवति। जब एक्शन का रिएक्शन न भवति तदा आनंदस्य अनुभूति न भवति। अतः रिएक्शन आवश्यकम अस्ति, प्रतिक्रिया आवश्यकी अस्ति। अतः ये न उक्तवन्तः, जो नहीं बोले हैं, अधुना स्वस्य उदर गैस निष्कासनं करोतु, उदरे या वायु अस्ति उच्चैः वदन्तु, दूरे कुर्वन्तु। अस्तु, तो भवन्तः न वदन्ति, अतः किं भवति, उत्साहः अपि न भवति। सामने से जब एक्शन रिएक्शन आता है तो सामने वाले को डबल जोश आता है गाने का। सर गाने का शब्द, गाने का शब्द लिरिक्स जरा भेजे तो अच्छा रहेगा, साथ साथ गा सकते हैं। वो स्क्रीन शेयर कर दूं क्या? हाँ प्लीज करिए, तो हम लोग गा सकते हैं ना साथ में, तो शब्द याद नहीं रहते हम लोग को। अच्छा, सत्यम वदति अहम एकम चित्रम स्वीकरोमि, स्क्रीन शेयर करोमि अधुना एव। फिर एक्शन कैसे करेगा स्क्रीन शेयर किए तो? जी एक्शन नहीं होगा, एक्शन का आप गा रहे हैं वही तो एक्शन है। जी अभी अधुना एव करोमि, दूसरे डिवाइस द्वारा अहम एक्शन अपि करोमि। दृश्यते? आं महोदय। आं महोदय। शयने रोगी भवति असक्तः, मादृशः कोऽपि निर्धनः भवति, दीनः भवति, स किं करोति? दीनः किमपि न दातुं शक्तः, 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 वृद्धः न भरं वोढुं शक्तः, वृद्धः न भरं वोढुं शक्तः, ईर्षुः कमपि न सोढुं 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 शक्तः, नैव धावितुं स्थूलः शक्तः, नैव धावितुं स्थूलः शक्तः। अधुना द्वितीय डिवाइस द्वारा अहम एक्शन अपि अस्माकं यत् भावभङ्गिमा अपि दर्शयितुं शक्नोमि। अस्तु, लोभी शान्ता स्वप्तुम् अशक्तः, लोभी शान्ता स्वप्तुम् अशक्तः, अलसः मूर्खः निद्रायुक्तः, अलसः मूर्खः निद्रायुक्तः, कार्यं किमपि न कर्तुं शक्तः, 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 सदैव मिथ्याचरणे शक्तः, सदैव मिथ्याचरणे शक्तः, नैव स सत्यं द्रष्टुं शक्तः, नैव स सत्यं द्रष्टुं शक्तः, नैव स सत्यं द्रष्टुं शक्तः, नैव स द्रष्टुं शक्तः। कः किं कर्तुं न शक्नोति, कौन क्या नहीं कर सकता है। एतस्य विषये एतत् गीतम् आसीत्, गीतं कथां हास्यकणिकाम् इतोपि अद्यतनया अस्माकं चर्चा आसीत् लटलकार विषये, वर्तमानकाल विषये, एकवचन विषये, बहुवचन विषये। प्रथम पुरुषः उत्तम पुरुषः, प्रथमे पुरुषे एकवचनम, प्रथमे पुरुषे बहुवचनम, उत्तमे पुरुषे एकवचनम, उत्तमे पुरुषे बहुवचनम। अधुना चिन्तयन्तु भवन्तः,
उत्तमे पुरुषे एकवचने अहम, बहुवचने वयम्। उत्तमे पुरुषे अहम वयम केवलं द्वयम्। प्रथमे पुरुषे काचित् समस्या भवति, तत्र यदि एकः अस्ति चेत् एकवचनं, बहवः सन्ति चेत् बहुवचनं, तर्हि समस्या न भवति। आपको एतावदेव ध्यान रखना अस्ति, अहम वयम उत्तम पुरुषे भवति। अहम पठामि, अहम लिखामि, अहम खादामि, अहम चलामि, अहम वदामि, अहम गायामि, अहम शृणोमि, अहम पश्यामि, अहम पतामि, अहम उत्तिष्ठामि, अहम धावामि, अहम खेलामि, अहम ददामि, अहम स्वीकरोमि, अहम पिबामि। स्पष्टमस्ति? तथैव बहुवचने वयं वदामः, वयं लिखामः, वयं गायामः, वयं चलामः, वयं खादामः, वयं पिबामः, वयं पश्यामः, वयं शृणुमः, वयं दद्मः। स्पष्टमस्ति? एक वचने सः पठति, सः लिखति, सः गायति, सः हसति, सः चलति, सः नृत्यति, सः आगच्छति, सः गच्छति, सः पश्यति, सः पतति, सः उत्तिष्ठति, सः धावति, सः क्रीडति, सः नृत्यति। स्पष्टमस्ति? ते गायन्ति, ते पठन्ति, ते लिखन्ति, ते चलन्ति, ते आगच्छन्ति, ते गच्छन्ति, ते खादन्ति, ते पिबन्ति, ते ददति। स्पष्टमस्ति? तो अद्यतनया अस्माकं चर्चा आसीत् सा लटलकार विषये, वर्तमान काल विषये। प्रथमे पुरुषे एकवचनं बहुवचनं, उत्तमे पुरुषे एकवचनं बहुवचन विषये आसीत्। यदि संदेहः अस्ति, कोऽपि किमपि प्रष्टुम् इच्छति चेत् पृच्छतु, अन्यथा समापनं कुर्मः। आम् महोदय, आम् महोदय, महोदय, महोदय शृणोमि शृणोमि महोदय, एकः प्रश्नः अस्ति। बोलिए, शृणोमि अहम। महोदय, जैसे यथा कर्ता अस्ति तथा क्रिया अस्ति, किन्तु महोदय अहं मध्ये कर्म कथं यूज अस्ति अहं न समीचीनम्। भवती न अवगच्छति तत्र प्रयोगं कथं करोमि? आम् महोदय। महोदय कन्फ्यूजन अस्ति मध्ये किं शब्दे प्रथम, जैसे प्रथमा विभक्ति, द्वितीया विभक्ति कथं प्रयोगस्य कर्तुं कुर्वन्ति? भवती कति वर्षीया अस्ति? करोति। कति वर्षीया अस्ति? किं महोदय? भवती कति वर्षीया अस्ति? अहं सर एज नहीं पूछते। नहीं, वो एज द्वारा किंचित वक्तुम् इच्छामि। कति वर्षीया अस्ति भवती? महोदय 25 वर्षीया अस्ति। यदा भवती 10 वर्षीया आसीत् अथवा 15 वर्षीया आसीत् अथवा 5 वर्षीया आसीत्, तदा यथा भवती धावती स्म, जैसे दौड़ती थी, अधुनापि तथैव धावति वा? अभी भी वैसे ही दौड़ते हो? ना महोदय, भवती बालिका आसीत्, लघु बालिका आसीत्, 1 वर्षीया 2 वर्षीया, यदा भवती चलति स्म, अग्रे भवती तथैव चलति स्म अथवा वेगेन चलति स्म? मध्यम मंदं चलति। पूर्वं मंदं मंदं चलति स्म, पश्चात् धावति स्म। कथं धावति स्म? महोदय अभ्यास द्वारा। अभ्यास द्वारा। यदा भवती प्रथमे वारे भवती अलिखितवती, किं साक्षात् अलिखितवती? न, बहुवारं भवत्याः माता पिता गुरवः उपरि एवं रेखां करोतु, पश्चात् एवं करोतु, एवं करोतु, कृत्वा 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 अधुना भवती वाक्यानि वदति। तथैव यदा भवती अधिक अभ्यासं करिष्यति तदा स्वतः ज्ञानं भविष्यति कि अत्र प्रथमा विभक्ति, अत्र द्वितीया विभक्ति, अत्र तृतीया विभक्ति, अत्र चतुर्थी। इतनी लंबी चर्चा मैंने इसलिए की कि आपको ये समझाने के लिए कि बेटा इसमें केवल एक ही उपाय है, वो है अभ्यास। एतादृशं किमपि नास्ति यत् अहं भवत्याः कृते प्रेषयामि, भवती मुखे स्थापयति, ब्रह्मज्ञानी भवति, एवं न भवितुं शक्नोति। भवती अधिकम् अभ्यासं करिष्यति, स्वतः ज्ञानं भविष्यति। अत्र अधिकरण कारकम् अस्ति, अत्र संप्रदान कारकम् अस्ति, अत्र वो कर्ता ने कर्म को करण कारकम् अस्ति।
अहं समीचीनं किन्तु अहं प्रयोगस्य प्रयोगं न अस्ति न करोति तदेव नहीं कर कविताजी पाती न शक्नोमि तदेव कविताजी अहं वदामि अहं गणितं न जानामि, अहम् आङ्ग्लं न जानामि, अहं विज्ञानं न जानामि। एका समस्या अस्ति। अहं केवलम् एतदेव वदामि न जानामि न जानामि। यदि अहं समीपे गच्छामि पठामि, मेहता महोदयां पृच्छामि, दुबे महोदयं पृच्छामि, गुंगे महोदयां पृच्छामि, ते जानन्ति, ते मां वदन्ति कि ऐसे करो ऐसे करो, और मैं बार बार पढ़ूंगा तो स्वतः मुझे उसका ज्ञान हो जाएगा, भान हो जाएगा, मान हो जाएगा, अभिमान हो जाएगा। यदि मैं डरता ही रहूंगा तो उसके लिए किम अस्ति भवती अधिकाधिकम् अभ्यासं करोतु। यदा भवती अधिकाधिकम् अभ्यासं करिष्यति तदा एतस्याः समस्यायाः समाधानं भविष्यति। मम कथनस्य अभिप्रायः एषः अस्ति। तो इसमें मैं भी आपकी ज्यादा सहायता नहीं कर पाऊंगा। कारणं किम् अस्ति, अत्र सामूहिकी कक्षा चलति। यदि एकस्याः एकस्य कृते यदि अधिकं समयं यदि अहं तत्र मम गच्छति तर्हि अन्ये चिन्तयन्ति यार इसका कोई रिश्ता है तो सारा टाइम तो एवं भवति। तो और यदि समस्या भवति चेत वैयक्तिकं पृच्छतु पश्चात् कि अत्र अहं किंचित ज्ञातुम् इच्छामि। एक दो को तो बता सकता हूँ लेकिन पूरा ही नहीं बता सकता ना। वो जो अपना विभक्ति का एक सेशन चला था, भवती तत्र आसीत् अथवा न आसीत्? न महोदय। तदा एव तो एषा समस्या अस्ति। अत्र यद् अस्माकम् इंटरमीडिएट स्तर आसीत्, प्रथमे स्तरे विभक्ति पाठनम् आसीत्। प्रथमा द्वितीया तृतीया चतुर्थी पंचमी षष्ठी सप्तमी एकस्मिन् दिने एका विभक्ति ऐसे पढ़ाई थी। तो तत्र किम् आसीत्, तत्र संपूर्ण ज्ञानं प्रथमा कुत्र भवति, द्वितीया कुत्र भवति, तृतीया कुत्र भवति, चतुर्थी कुत्र भवति, पंचमी कुत्र भवति, षष्ठी कुत्र भवति, सप्तमी कुत्र भवति, एतस्य विषये अस्माकं पाठनम् आसीत्। तो अग्रे भविष्यति तदा भवती स्वीकरोतु, तदा एव ज्ञानं भविष्यति। आम् महोदय। मध्ये कोऽपि आगच्छति तदा एषा एव समस्या भवति। यदि स्तरानुसारं, तभी तो हमने प्रथम स्तरः, द्वितीय स्तरः, तृतीय स्तरः, चतुर्थ स्तरः एवं वयं पाठितवन्तः। सम्यक्। और यदि इच्छति चेत् तेषां भवती चलचित्रं द्रष्टुं शक्नोति। यूट्यूब उपरि गच्छति, तत्र सर्वम् अस्ति। वयं तत्र स्थापितवन्तः, उसका लाइव टेलीकास्ट किया था, तो वो अभी रिकॉर्डेड है संस्कृत भारती दिल्ली यूट्यूब पेज उपरि। तत्र यदि भवती पश्यति चेत् किं भवति, संपूर्णं ज्ञानं भविष्यति। 5 घण्टा गमिष्यति, 5 होरा गमिष्यन्ति, भवती संपूर्णम् अवगमिष्यति। सम्यक्। आम् महोदय। जी जी। अन्यः कोऽपि किमपि प्रष्टुमिच्छति, अन्य कोऽपि किमपि प्रष्टुमिच्छति? गुरुजी, मुझे एक शंका है। अभी आपने जो कथा सुनाई थी उसमें अहम गच्छे ऐसा एक शब्द आया था, तो उसका लकार कौन सा है? अहम गच्छे, अहम यच्छे यच्छे। तत् किम् अस्ति महोदय, तत् आत्मनेपदी धातु अस्ति। तत्र गच्छतु, आत्मनेपदी धातु अस्ति तत्र। अत्र वयं किम् अस्ति तदेव पाठयामः, परस्मैपदी। तत्र आत्मनेपदी धातु अस्ति। तो आत्मनेपदी निकालो बेटा, आत्मनेपदी धातु विषये अधुना वयं न पाठयामः, कारणं बहु क्लिष्टं भवति। अग्रे बहु अग्रे भविष्यति। वो लोट लकार कौन सा है? वो लोट है क्या? लट लकारी ही है, लेकिन किम् अस्ति, आत्मनेपदी अस्ति, बहुत दूर की बात अस्ति। अतः भवती तस्य विषये चिन्तनं न करोतु, कारणं क्लिष्टं भवति, बहु क्लिष्टं। तो स्तरानुसारं यदा वयम् अग्रे गमिष्यामः तदा पठिष्यामः। एषः मम अभिप्रायः अस्ति। इच्छति चेत् अहं प्रेषयिष्यामि, चिन्ता नास्ति। इच्छति चेत् समूहे प्रेषयिष्यामि। परन्तु तत् किम् अस्ति, वो अधुना यत् चलति तद् अनुकूलं नास्ति। अधुना चलति केवलं परस्मैपदी, लट् लकार चलति। तो तत् सम्बन्धितं यदि प्रेषयामि चेत् सम्यक् भवति। अन्यत् प्रेषयामि चेत् अन्येषां कृते कन्फ्यूजन भवति, संदेह भवति, ये कहाँ से भेज दिया, क्या है, हमें तो आता ही नहीं। फिर पलायनं कुर्वन्ति, भग जाएंगे फिर। अतः वयं पूर्वं किं कुर्मः, तर्जनीं स्वीकुर्मः, पश्चात् अनामिकां, पश्चात् मध्यमां, पश्चात् पूर्वं कनिष्ठिकां, पश्चात् अनामिकां, पश्चात् मध्यमां, पश्चात् तर्जनीं, पश्चात् अंगुष्ठं, पश्चात मणिबंधम स्वीकुर्मः। जब पक्का हो जाएगा ना कि ये नहीं बहेगा, पश्चात अत्र आगच्छामः। यदि पूर्वम् अत्र आगच्छामः चेत् एवं भवति, छोड़ किमर्थं मां हस्तं स्वीकरोति। अतः शनैः शनैः अग्रे गच्छामः। अस्तु, धन्यवाद। अस्तु, तर्हि चलामः। दुबे जी, मेहता जी, गुंगे जी,
और किम अस्ति अपना रावल जी, लता जी, पांचाली जी, विजया लक्ष्मी जी, चलामः पुनर्मिलामः। पुनर्मिलामः। रावल जी कुत्र वसति? कलकत्ता नगरे वसामि। कुत्र? कलकत्ता नगरे वसामि। कोलिकाता नगरे? आम् महोदय। भवान् तु उत्तराखण्डी प्रतीयते भो। नो नो, गुजराती। गुजराती? आम् महोदय। रावल गुजरात मध्ये भवन्ति? हाँ महोदय। अस्तु, अत्र उत्तर परेश रावल। जी जी जी, हाँ हाँ, सत्यं, सम्यक्, सत्यं सत्यं। व्यास जी नमस्ते। बंगालतः अस्ति व्यास जी? राजस्थान प्रान्तस्य जोधपुर नगरे। ओहो, झुंझुनू जनपदात् अस्मि अहं। जोधपुर, अच्छा, ओके ओके। जी जी राजस्थान प्रान्तस्य। जी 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 जी। विजयलक्ष्मी जी भवती कुतः अस्ति? मंगलूरु नगरे, कर्नाटक।